श्रीहरये नमः। दशका 21 भगवत उपासना प्रकारम in Jambudweepam and other dweepas. वृत्तं वसन्ततिलकम्। मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरीप्रधानवनिताजनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानं सङ्कर्षणात्मकमधीश्वर संश्रये त्वां। भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देव हयशीर्षतनुं भवन्तम्। ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्धज्ञानप्रदं नरहरिं भगवन् भवन्तम्। वर्षे प्रतीचि ललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्कं लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानं तस्या प्रियाय धृतकामतनुं भजे त्वाम्। रम्ये युदीचि खलु रम्यगनाम्नि वर्षे तद्वर्षनाथ मनुवर्य सपर्यमाणं भक्तैकवत्सलम् अमत्सरहृत्सुबान्धं मत्स्याकृतिं भुवननाथ भजे भवन्तम्। वर्षं हिरण्मयः समाह्वय मौतराहम् आसीनमद्रिधृतिकर्मटकामडाङ्कं संसेवते पितृगणप्रवरोर्यमायं तं त्वां भजामि भगवन् परचिन्मयात्मन्। किं चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रकृष्टगणपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते। यां यां दिशं भजति किम्बुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिरामः परमाद्भुतरूपशाली रामात्मक परिलसन् परिपाहि विष्णो। श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः अकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसख परिपाहि भूमन्। प्लाक्षेर्करूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनि वह्निरूपं क्रौजेम्बुरूपमथ वायुमयं च शाके त्वा ब्रह्मरूपमयि पुष्करनाम्नि लोकाः। सर्वैर्ध्रुवादिभिरुडुप्रगरैर्ग्रहैश्च पुच्छादिकेष्ववयवैष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासु रुन्धि नरगं मम सिन्धुशायिन्। पातालमूलभुवि शेषतनुं भवन्तं लोलैककुण्डलविराजि सहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदा गुरुगेहनाथ। गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते। श्रीहरये नमः। दशका 22 अजामिल उपाख्यानम्। वृत्तं वंशस्थम्। अजामिलो नाम महीसुरपुरा चरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिरा काननमेत्य दृष्टवान् सुदृष्टशीलां कुलडां मदाकुलां स्वतः प्रशान्तोऽपि तदा हृदाशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः ददौ भवन्नामयुते सुते रतिम्
समृत्युकाले यमराजकिङ्करां भयङ्करां स्त्रीन विलक्षयन् बिया पुरा मना त्वत्स्मृतिवासनाबलाद् जुहाव नारायणनामकं सुतम् दुराशयस्याभि तदा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरो बिभेतुर्भवदीयपार्षदाः चतुर्भुजा पीतपटा मनोहराः अमुञ्च सम्भाष्य विकर्षतो बडान् विमुञ्च देत्यारुरुदुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृते विभो दण्डनमस्ति पण्डिताः न निष्कृति किं विदिता भवादृशा इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासना अनन्दसेवा तु निकृन्दति द्वयि इति प्रभो त्वत्पुरुषा बभाषिरे अनेन वो जन्मसहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीनामभयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्याभिमुकुन्दकीर्तनं दहत्य गौगान् महिमास्य तादृशः यदाग्निरेदांसि यदौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे इति हृदैर्याम्यबडैरपाश्रिते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चनकालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिच्छदुच्चकैः सदेव वातालयनाथ पाहि मा गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते श्रीहरये नमः दशका 23 दक्षचरितं चित्रकेतुवाक्यानि वृत्तं वसन्ततिलकम् प्राचेदसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनं व्यतीत सर्गविवृद्धिकामः आविर्बभूवित तदा लसदष्टबाहुः तस्मै वरं ददित तां च वधूमसिग्नी तस्यात्मजास्त्वयुधमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्त्वं ऋषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरतस्तस्य स विश्वरूपः त्वत्स्तोत्रवर्णिदमजावयतीन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्शूरसेनविषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावाद् लब्ध्वैकपुत्रमततत्र हदे सपत्नीसङ्कैरमुह्यदवशस्तव माययासौ तं नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिं न्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोद्धलब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्डमधिरन्वभजद्भवन्दम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुदिः सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः
दत्त्वात्मतत्त्वमनुगृह्य तिरोददाथ त्वद्भक्तमौलिरतः सोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्कापयन् गुणगणं तव सुन्दरीभिः सङ्कादिरेहरहितो ललितं चचार अत्यन्तसङ्कविलयाय भवत्प्रणुन्नः नूनं सरौप्यगिरिमाप्य महत्समाजे निःशङ्गमङ्गकृतवल्लभमङ्कजारिं तं शङ्करं परिहसन् नुमयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतपदं ते त्वत्सेवनेन दिदिरिन्द्रवदोद्यतापि तान् प्रत्युतेन्द्रः सुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमा पवनालयेश गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते श्रीहरये नमः दशका 24 प्रह्लादचरितम् वृत्तं शिखरिणी हिरण्याक्षे पौत्री प्रवरवपुषा देवभवता हते शोकक्रोध क्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भः कशिपुरमरारादिसतसि प्रतिज्ञामातेने तव किल वदार्थं मधुरिपो विधातारं घोरं सकलु तपसि त्वा न चिरतः पुरः साक्षात्कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रात् अहरददिवं त्वामगणयन् निहन्तुं त्वां भूयः तव पदमवाप्तस्य चरिभोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा न दन्नुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् वियायातं मत्वा सकलुजिदकाशी निवभृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणेः अधिगत भवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्य त्वयिरतिं गतस्त्वद्भक्तानां वरद परमोदाहरणता सुरारीणां हास्यं तव चरणदास्यं निजसुते सदृष्ट्वा दुष्टात्मा गुरुभिरसि शिक्षच्चिरममुं गुरुप्रोक्तं चासौ इदमिदमभद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृते अधीतेषु श्रेष्ठं किमिति परिपृष्टे ततनये भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमधिरस्येत्यभिविदन् वदोपायानस्मिन् व्यतनुद भवत्पादशरणे सशूलैराविद्धः सुबहुमतितो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनशनगराहारवितुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो त्वयि नस्त्यात्मत्वात् किमपि न निपीडामपजद तदशङ्काविष्टः स पुनरधिदुष्टोऽस्य जनको गुरुक्त्या तद्गेहे किल वरुणपाशैस्तमरुणद् गुरोश्चासान्निध्ये स पुनरनुगां दैत्यतनयां
भवद्भक्तेस्तत्त्वं परममभिविज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं वृषान्तप्राहैनं कुलहतक कस्ते बलमिति बलं मे वैकुण्ठः तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलं निधि धीरोऽयमगदीद् हरे क्वासौ सकलजगदात्मा हरिरिति प्रबिन्दे स्मस्तम्भं चलितकरवालो दितिसुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृठय मा दशगा 25 नरसिंह अवतारम् वृत्तं शार्दूलविक्रीडितम् स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतम् कम्बः कश्चन सम्बपात चलितोऽप्यम्भोजभूर्विष्टराद् दैत्ये दिक्षु विसृष्टचक्षुषि महासंरम्भिणी स्तम्पतः सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फूर्जद्धवलोग्ररोमविकसद्वर्ष्मा समाजृम्पताः तप्तस्वर्णः सवर्णगूर्णदधिरूक्षाक्षं सडाकेसर प्रोत्कम्बप्रणिकुम्भिदाम्बरमहो जीयात्तवेदं वपुः व्याप्तमहादरी सखमुखं गड्गोग्रवल्गन्महाजिह्वा निर्गमदृश्यमानसुमहा दंष्ट्रायुगोडामरम् उत्सर्पद्बलिभङ्गभीषणहनुं ह्रस्वस्तगीयस्तर ग्रीवं पीवरदोषदोद्गदनख क्रूरांशुधूरोल्बणम् व्योमोल्लङ्घि घनाघनोपमघन प्रध्वान निर्धावित स्पर्धालुप्रकरं नमामि भवतः तन्नारसिंहं वपुः नूनं विष्णुरयं निहन्यमुमिति भ्राम्यद्गदाभीषणम् दैत्येन्द्रं समुपाद्रवन्दमधृताः दोर्भ्या पृथुभ्याममुं वीरो निर्गलितोदगड्गपलगौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपादभुवनग्रासोद्यतं त्वामहो भ्राम्यन्दं दिदिजाधमं पुनरपि प्रोद्गृह्य दोर्भ्यां जवाद् द्वारे थोरुयुगे निपात्य नखरान् व्युत्थाय वक्षो भुवि निर्बिन्दन्नधिगर्भनिर्भरगलत् रक्ताम्बुबद्धोत्सवम् पायमुदैरयो बहुजगत्संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तो न मद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं चाकाद्यमाने त्वयि भ्राम्यद्भूमिविकम्बिताम्बुधिकुलं व्यालोलशैलोत्करम् प्रोत्सर्पत्खचरं चराचरमहो दुस्तामवस्थां ददौ तावन्मां सवपा करालवपुषं घोरान्ध्रमालाधरम् त्वामद्य सबमिद्धरोषमुषितं दुर्वारघुर्वारवम् अभ्येतुं न शशाक कोऽपि भुवने
दूरे स्थिता भीरवः सर्वे शर्वविरिञ्जवासवमुखाः प्रत्येकमस्तोषत भूयोऽप्यक्षदरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयो नमत्यपवये कारुण्यभाराकुलः शान्तस्त्वं करमस्य मूर्ध्नि समदाः स्तोत्रैरथोद्गायतः तस्यागामधियोऽभितेनितवरं लोकाय चानुग्रहम् एवं नाडितरौद्रचेष्टितविभो श्रीतापनीयाभिध श्रुत्यन्त स्फुटगीत सर्वमहिमन् अत्यन्तशुद्धाकृते तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परोऽलङ्कयेद् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते।